हरिः ओम्। अथ श्रीमद्भागवते महापुराणे एकादशस्कन्धे षष्ठोऽध्यायः। श्रीशुक उवाच। अथ ब्रह्मात्मजैर्देवैः प्रजेशैरावृतोऽभ्यगात् भवश्च भूतभव्येषो ययौ भूतगणैर्वृतः। इन्द्रो मरुद्भिर्भगवान् आदित्या वसवोऽश्विनौ ऋभवोऽङ्गिरसो रुद्रा विश्वे साध्याश्च देवताः गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यकाः ऋषयः पितरश्चैव सविद्याधरकिन्नराः द्वारकामुपसञ्जग्मुः सर्वे कृष्णदिदृक्षवः। वपुषा येन भगवान् नरलोकमनोरमः यशोवितेने लोकेषु सर्वलोकमलापहम् तस्यां विभ्राजमानायां समृद्धायां महर्षिभिः व्यचक्षता वितृप्ताक्षाः कृष्णमद्भुतदर्शनम् स्वर्गोद्यानोपगैर्माल्यैर्छादयन्तो यदुत्तमम् गीर्भिश्चित्रपदार्थाभिस्तुष्टुवोर्जगदीश्वरम्। देवावूचुः न तास्मते नाथ पदारविन्दं बुद्धीन्द्रियप्राणमनोवचोभिः यच्चिन्त्यतेऽन्तर्हृदि भावयुक्तैर्मुमुक्षुभिः कर्ममयोरुपाशात् त्वं मायया त्रिगुणयात्मनि दुर्विभाव्यं व्यक्तं सृजस्यवसि लुम्पसि तद्गुणस्थः नैतैर्भवानजितकर्मभिरज्यते वै यत्स्वे सुखे व्यवहितेभिरतो न वद्यः शुद्धिर्नृणां न तु तथेड्य दुराशयानां विद्याश्रुताध्ययनदानतपः क्रियाभिः सत्त्वात्मनां वृषभते यशसि प्रवृद्ध सच्छ्रद्धया श्रवणसंभृतया यथा स्यात् स्यान्नस्तवाङ्घ्रिरशुभाशय धूमकेतुः क्षेमाय यो मुनिभिरार्द्रहृदोह्यमानः यस्सात्मतैः समविभूतय आत्मवद्भिर्व्यूहैर्चितः सवनशः स्वरतिक्रमाय यश्चिन्त्यते प्रयतपाणिभिरध्वराग्नौ विधिनेश हविर्गृहीत्वा अध्यात्मयोग उत योगिभिरात्ममायां जिज्ञासुभिः परमभागवतैः परिष्टः पर्युष्टया तव विभो वनमालयेयम् संस्पर्धिनी भगवती प्रतिपत्निवच्छ्रीः यस्तु प्रणीतमुपयार्हणमाददन्नो भूयात् सदाङ्घ्रिरशुभाशयधूमकेतुः केतुस्त्रिविक्रमयुतत्रिपतत्पताको यस्ते भयकरो सुरदेवचम्बोः स्वर्गाय साधुषुखलेष्वितराय भूमन् पादः पुनातु भगवन् भजतामघं नः न स्योत गावैव यस्य वशे भवन्ति ब्रह्मादयस्तनुभृतो मिथुरर्द्यमानाः कालस्य ते प्रकृतिपूरुषयोः परस्य शम्नस्तनोतु चरणः पुरुषोत्तमस्य अस्यासि हेतुरुदयस्थितिसंयमानां
अव्यक्तजीवमहतामपि कालमाहुः सोऽयं तृणाभिरखिलापचये प्रवृत्तः कालो गभीररय उत्तमपुरुषस्त्वम् त्वत्तः पुमान् समधिगम्य यया स्ववीर्यं धत्ते महान्तमिव गर्भममोघवीर्यः सोऽयं तयानुगत आत्मन आण्डकोशं हैमं ससर्ज बहिरावरणैरुपेतम् तत्तस्थुषश्च जगतश्च भवानधीशो यन्माययोत्थ गुणविक्रिययोपनीतान् अर्थान्युषन्नपि ऋषिकपतेन लिप्तो येन्ये स्वतः परिहृतादपि बिभ्यति स्म स्मायावलोकलवदर्शितभावहारी भ्रूमण्डलप्रहितसौरतमन्त्रशौण्डैः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितुं कर्णैर्न विद्याः विभ्यस्तवामृतकथोदवहास्त्रिलोक्याः पादावनेजसरितः शमलानि हन्तुम् आनुश्रवं श्रुतिभिरङ्घ्रिमसङ्गसङ्गैस्तीर्थद्वयं शुचिशदस्त उपस्पृशन्ति बादरायणीरुवाच इत्यभिष्टूय विबुधैः शेषशतधृतिर्हरिम् इत्यभिष्टूय विबुधैः शेषशतधृतिर्हरिम् अभ्यभाषत गोविन्दं प्रणम्याम्बरमाश्रितः ब्रह्मोवाच भूमेर्भारावताराय पुरा विज्ञापितः प्रभो त्वमस्माभिरशेषात्मंस्तन्तथैवोपसादितं धर्मश्च स्थापितः सत्सु सत्यसन्धेषु वै त्वया कीर्तिश्च दीक्षु विक्षिप्ता सर्वलोकमलापः अवतीर्य यदोर्वंशे बिभ्रद्रूपमनुत्तमं कर्माण्युद्धामवृत्तानि हिताय जगतो कृताः यानि ते चरितानीश मनुष्याः साधवः कलौ शृण्वन्तः कीर्तयन्तश्च तरिष्यन्त्यञ्जसा तमः यदुवंशेऽवतीर्णस्य भवतः पुरुषोत्तम शरच्छतं व्यतीयाय पञ्चविंशाधिकं प्रभो नाधुना तेऽखिलाधार देवकार्यवशेषितं कुलं च विप्रशापेन नष्टप्रायमभूदिदम् ततस्वधाम परमं विशस्व यदि मन्यसे सलोकान् लोकपालान्नः पाहि वैकुण्ठकिङ्करान्। श्री भगवानुवाच अवधारितमेतन्मे यदार्थ विबुधेश्वर कृतं वः कार्यमखिलं भूमेर्भारोऽवतारितः तदिदं यादवकुलं वीर्यशौर्यश्रियोद्धतं लोकं जिगृक्षद्रुद्धं मे वेलयैव महार्णवः यद्यसंवृत्य दृप्तानां यदूनां विपुलं कुलं गतास्म्यनेन लोकोऽयम् उद्वेलेन विनङ्क्ष्यति इदानीं नाशारब्धः कुलस्य द्विजशापतः यास्यामि भवनं ब्रह्मन् एतदन्ते तवानघ। श्रीशुक उवाच इत्युक्तो लोकनाथेन
स्वयंभू प्रणिपत्यतां सह देवगणैर्देवः स्वधाम समपद्यत। अथ तस्यां महोत्पातान् द्वारवत्यां समुत्थितान् विलोक्य भगवानाह यदुवृद्धान् समागतान्। श्री भगवानुवाच एते वै सुमहोत्पाता व्युत्तिष्ठानीह शापश्च नः कुलस्यासीत् ब्राह्मणेभ्यो दुरत्ययः न वस्तव्यमिहास्माभिर्जिजीविषुभिरार्यकाः प्रभासं सुमहत्पुण्यं यास्यामोऽद्यैवमाचिरम् यत्र स्नात्वा दक्षशापात् गृहीतो यक्ष्मणो डुराट् विमुक्तः किल्बिषात् सद्यो भेजे भूयः कलोदयम्। वयं च तस्मिन्नाप्लुत्य तर्पयित्वा पितॄन् सुरान् भोजयित्वा शिजो विप्रान् नानागुणवतान्दसा तेषु दानानि पात्रेषु श्रद्धयोक्त्वा महान्ति वै वृजिनानि तरिष्यामो दानैर्नौर्भिरिवार्णवम्। श्रीशुक उवाच एवं भगवतादिष्टा यादवा कुलनन्दन गन्तुं कृतधियस्तीर्थं स्यन्दनान् समुयुयुजन्। तन्निरीक्ष्योद्धवो राजन् श्रुत्वा भगवतोदितं दृष्ट्वारिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विविक्त उपसंगम्य जगतामीश्वरेश्वरं प्रणम्य शिरसा पादौ प्राञ्जलिस्तमभाषत। उद्धव उवाच देवदेवेश योगेश पुण्यश्रवणकीर्तन संहृत्यैतत्कुलं नूनं लोकं सन्त्यक्ष्यते भवान्। विप्रशापं समर्थोऽपि प्रत्यहन्न यदीश्वरः नाहं तवाङ्घ्रिकमलं क्षणार्धमपि केशव त्यक्तुं समुत्सहेनाथ स्वधाम नय मामपि। तव विक्रीडितं कृष्ण नृणां परममङ्गलं कर्णपीयूषमास्वाद्य त्यजन्त्यन्यस्पृहां जनाः शय्यासनाटनस्थान् स्नानक्रीडाशनादिषु कथं त्वां प्रियमात्मानं वयं भक्तास्त्यजेमहि। त्वयोपभुक्तस्रग्गन्ध वासोऽलङ्कारचर्चिताः उच्छिष्टभोजिनो दासास्तव मायां जयेमहि। वातरश्नाय ऋषयः श्रमणा ऊर्ध्वमन्थिनः ब्रह्माख्यं धाम ते यान्ति शान्ताः सन्न्यासिनो मलाः। वयं त्विह महायोगिन् भ्रमन्तः कर्मवर्त्मसु त्वद्वार्तया तरिष्यामस्तावकैर्दुस्तरं तमः। स्मरन्तः कीर्तयन्तस्ते कृतानि गदितानि च गत्युत्स्मिते क्षणक्ष्वेरि यन्नृलोकविडम्बनं। श्रीशुक उवाच एवं विज्ञापितो राजन् भगवान् देवकीसुतः एकान्तिनं प्रियं भृत्यम् उद्धवं समभाषत। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 6ोऽध्यायः। श्रीकृष्णार्पणमस्तु।